नमस्कारः स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृत वार्ता प्रसारणे अहमस्मि विभाविष्टः सम्प्रति अद्यतन वार्ताः उत्तर प्रदेशे मुजफ्फरनगर जनपदे हिंसा प्रचोदनार्थं तत्रत्येन अन्यतम न्यायालयेन गतदिने षोडश नेतृन् विरुद्ध प्रत्याभूति विहीनाः निग्रहणादेशाः प्रसारिताः चत्वारिंशत् जनानां प्राणापहरणी अस्मिन् कांडे संलिप्तेषु एषु नेतृषु पञ्च विधायकाः अपि अन्यतमाः भाजपादलस्य बसपादलस्य च प्रत्येकं विधायकद्वयं कांग्रेसदलस्य भारतीय किसान यूनियन दलस्य च प्रत्येकं एकैकं विधायकः निग्रहणादिष्टेषु समाविष्टः अत्रांतरे लखनऊ नगरे विधानसभा परिसरे भाजपा नेत्र्या उमा भारत्या प्रशासनं प्रतिबोधितं यत् निग्रहणानि विधीयन्ते चेत् गंभीर परिणामाः अनुभवितव्या उत्तर प्रदेशस्य मन्त्रिणा आजम खानेन भणितं यत् तत्विरोधी आरोपाः सत्यताम् आपद्यन्ते चेत् परुष दण्ड भाजनाय असौ तत्परः मुजफ्फरनगरीय हिंसाकाण्डं नियन्तुं राजकीय प्रभावकारणात् कृते विलम्बे विषये आरक्षिद्वयेन विज्ञापिते सति आजम खानः निन्दा पात्रतां गतो अस्ति सन्दर्भे अस्मिन् एकेन शासनेतर दृश्य प्रसार माध्यमेन गुह्य चित्रणं प्रस्तुतम् आसीत् उत्तर प्रदेश विधानसभायां विषयम् एनम् अधिकृत्य तुमुल कोलाहल अनुभूतः विपक्षीदलैः मुजफ्फरनगरीय हिंसाचरणस्य अव्यवस्थित नियमन प्रयासार्थं प्रशासनं कटु आलोचितम् प्रशासनेन मितव्ययिता विषय का उपायः घोषितः येषु अभिनव नियुक्ति प्रतिबंधः पञ्चताराङ्कित विश्राम गृहेषु सम्मेलनायोजन प्रतिबंधः अधिकारिणः च कृते उच्चस्तरीय वैमानिक यात्रा निषेधः अन्यतमः वित्तीय क्षति नियमनार्थं एवं अनुष्ठीयते प्रायेण वर्षावधये इमे उपायाः अवलम्बनीयाः वित्त मंत्रिणा पी चिदम्बरेण मितव्ययिता विषये विविध मंत्रालयानां वित्त सचिवेषु ज्ञापितेषु सत्सु तदनुवर्ति दिने वित्त मंत्रालयेन एतद्विषयिणी अधिसूचना प्रसारिताः राष्ट्रीय रिक्तानां संरक्षणार्थं स्थानिक समुदायानां समधिक सहभागार्थं प्रधानमंत्रिणा डॉक्टर मनमोहन सिंहेन समाकारितं नवदिल्ल्यां पुनर्नवीकृतं हुमायूं स्मारकं समुद्घाटयन् प्रधानमंत्री अस्य स्मारकस्य पुनर्जीवनार्थं प्रयुक्तां शासनिक शासनेतर सहभाग पद्धतिं प्रशंसितवान् विश्व रिक्त भूतं षोडश शताब्दीयं इदं स्मारक स्थलं षड्वर्षात्मक प्रयासानन्तरं पुनर्नवरूपताम् आपादितम् मुगल शासकस्य हुमायूनः मृत्योरनन्तरं नववर्षानन्तरं स्मारकमिदं विनिर्मितम् आसीत् राष्ट्रायतस्य राष्ट्रीय तापीय विद्युन्निगमस्य विंशोन्त्रिसहस्र मेगावाट् क्षमतान्वितं सिपात् स्थलीयं तापीय विद्युत् संयन्त्रं राष्ट्राय समर्पयितुं प्रधानमंत्री डॉक्टर मनमोहन सिंहः अद्य छत्तीसगढ़ राज्यं प्रयाति असौ रायगढ़ जनपदे लारा ग्रामे अस्य निगमस्य प्रस्तावितस्य चतुस्सहस्र मेगावाट् क्षमतान्वितस्य विद्युत् संयन्त्रस्य प्रथमचरणीय शिलान्यासम् अपि विधास्यति आंतरराष्ट्रीय कविपणिभ्य महत् सौकर्य रूपेण अमेरिकीय फेडरल वित्तीय संस्थया प्रतिमासिकं 85 अर्ब डॉलरात्मकं सहाय संपुटं यथावत् प्रवर्तयितुं निर्णीतम् अर्थव्यवस्थायां प्रगतिपरायां सत्याम् अस्य संपुटस्य निराकरणं व्यापक स्तरे आशंक्यते स्म तत्स्थाने संघीय नीति निर्धारकै वर्तमान वर्षाय आगामी वर्षाय च स्वीय प्रगति पूर्वानुमानानि अपचेतुं निर्णीतम् घोषणामिदम् अनुसृत्य अमेरिकीय समावेश विपणौ प्रगति प्रवृत्ति परिलक्षिता मुंबयां देशस्य इतरभागेषु दशादिनात्मक गणेशोत्सव आयोजनानन्तरं गतदिने लक्षशो भाविकै गणपति बप्पा मोरिया इति जयघोषपूर्वकं गणेश प्रतिमाः विसर्जिताः आप्रधपातं विसर्जन शोभायात्राः अवलोकायुतं विविध स्थानेषु जनसागरः संवित आसीत् अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत् श्वनूतनः वार्ता समुपादाय
पुनरागमिष्यामः। भवेत् तावत् शुभं मंगलम्।